प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमेव च एतद्विदितुमिच्छामि ज्ञानं ज्ञेयं च केशव। श्री भगवान उवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद् यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः। क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत क्षेत्रज्ञयोर्ज्ञानं यत्तद् ज्ञानं मतं मम। तत्क्षेत्रं यच्च जात्रिश्च जद्विकारी यतश्च जत् सायो यत्स्वभावश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतं छन्दभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः। महाभूतान्नहङ्कार बुद्धिरव्यक्तमेव च इंद्रियाणि दशैकञ्च पञ्चचेन्द्रियगोचराः। इच्छाद्वेषो सुखं दुःखं संघातुश्चेतनाधृति एतत्क्षेत्रं समासेन समीकारम् उदाहृतम्। अमानित्वम् अदम्भित्वम् अहिंसा शान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्म विनिग्रह। इंद्रियार्थेषु वैराग्यम् अनहंकार एव च जन्म मृत्यु जरा व्याधि दुःखो दोषानुदर्शनम्। असक्तिर् अनभिष्वङ्ग पुत्रदारो गृहादिषु नित्यं च समचित्तत्वम् इष्टानिष्टोपपत्तिषु। मयि चानन्न योगेन भक्तिरव्यभिचारिणी विविक्तदेशो सेवित्वम् अरतिर्जन संसदि। अध्यात्म ज्ञान नित्यत्वं तथ्यज्ञानार्थ दर्शनम् एतद् ज्ञानम् इति प्रोक्तम् अज्ञानं यदतन्नथा। ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञत्वा अमृतमश्नुते अनादिमत् परं ब्रह्मः न सत्तन्नासदुच्यते। सर्वतो पाणिपादं तत् सर्वतोक्षि शिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। सर्वेन्द्रिय गुणाभासं सर्वेन्द्रिय विवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभक्ति च। बहिरन्तश्च भूतानाम् अचरं चरमेव च सूक्ष्मत्वात् तद् अभिज्ञेयं दूरस्थं चान्तिके च तत्। अविभक्तं च भूतेषु विभक्तम् इव च स्थितं भूतभर्त्री च तद्ज्ञेयं ग्रसिष्णु प्रभविष्णु च। इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः। मद्भक्तो एतद्विज्ञाय मद्भावायुपपद्यते। प्रकृतिं पुरुषं चैव विद्यानादि उभौरपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान्। कार्यो करणकर्तृत्वे हेतु प्रकृतिरुच्यते। पुरुषो सुख दुःखानां भोक्तृत्वे हेतुरुच्यते। पुरुषो प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गस्य सादशरयोनि जन्मसु। उपद्रष्टा अनुमन्ता च भर्ता भोक्ता महेश्वर परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुष परः। यैवं वेत्ति पुरुषं प्रकृतिं च गुणैः सर्वथा वर्तमानोऽपि न स भूय अभिजायते। ध्यानात्मनि पश्यन्ति केचिद् आत्मानमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे
अन्ये तु एवम् अजानन्त श्रुत्वा अन्येभ्यो उपासते तेऽपि चातितरन्त्येव मृत्युं सुखी परायणाः यावत् सञ्जायते किञ्चित् स्वत्वं स्थावरजङ्गमम् क्षेत्रक्षेत्रज्ञयोर्संयोगात् तद्विद्धि भरतर्षभ। समः सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत्सु अविनश्यन्तं या पश्यति सा पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि नस्तात्मनात्मानं ततो याति परां गतिं। प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः या पश्यति तथात्मानम् अकर्तारं स पश्यति। यदा भूत पृथग्भावम् एकस्थम् अनुपश्यति ततो एव च विस्तारं ब्रह्म सम्पद्यते तदा। अनादित्वात् निर्गुणत्वात् परमात्मा अयमव्ययो शरीरोऽपि कौन्तेय न करोति न लिप्यते। यथा सर्वगतं सूक्ष्मात् आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते। यथा प्रकाशयत्येक कृष्णं लोकमिमं रवि क्षेत्रं क्षेत्री तथा कृष्णं प्रकाशयति भारत। क्षेत्रक्षेत्रज्ञयोरेवम् अंतरंज्ञान चक्षुषा भूत प्रकृति मक्षं च ये विदुर्जान्ति ते परम्। इति श्री महाभारते शतशास्त्रसंहितायां वैयासिकं भीष्मपर्वणि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे क्षेत्र क्षेत्र विभाग योगो नाम त्रयोदश अध्याय। ओम जदक्षरं परिभ्रष्टं मात्राहीनं च यद् भवेत् पूर्णं भवतु तत्सर्वं तत्प्रसादात् सुरेश्वरः। ओम तत्सत् ओम तत्सत् ओम तत्सत्।